जाग्रतो दूरमुदैति दैवम् ततु सुप्तस्य तथैवैति दूरङ्गमम् ज्योतिषाम् ज्योतिरेकम् तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणो यज्ञे गृह्णन्ति विदतेषु धीराः यदपूर्वम् यक्षमन्तः प्रजानाम् तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतम् प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदम् भूतम् भुवनम् भविष्यत्परिगृहीतममृतेन सर्वम् येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामयजुङ्गुषि यस्मिन् प्रतिष्ठिता रतनाभा विवाराः यस्मिंश्चिदग्मो सर्वमूतम् प्रजानाम् तन्मे मनः शिवसङ्कल्पमस्तु क्षमामण्डले भूपभूपालवृन्दैः सदा सेवितं यस्य पादारविन्दं मनश्चैन लग्नं गुरुरं नृपद्मे ततः किं